തപസ്യ പൂജ സ്റ്റോഴ്സ് പ്രസൻറ്റ് ഹോസ്പിറ്റലിന് സമീപം കോർട്ട് റോഡ് ആലത്തൂർ ഫോൺ എട്ട് എട്ട് നാല് എട്ട് എട്ട് പൂജ്യം ഏഴ് എട്ട് പൂജ്യം രണ്ട് ഏഴ് പൂജ്യം ഒന്ന് രണ്ട് ഏഴ് മൂന്ന് ഒന്ന് അഞ്ച് ഒന്ന് എട്ട് ഒമ്പത് ആറ് നാല് അഞ്ച് നാല് ഏഴ് എട്ട് നാല് നാല് പൂജ്യം श्रीगणेशारदागुरुभ्यो न श्रीकृष्णाय नमः श्रीमन्नारायणीयं दशकम् आर् विराट्स्वरूपवर्णनम् एवं चतुर्दश जगन्मयदा तव पादतलं वदन्ति पादोध्वदेशमभिदेव रसातलं ते गोल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमधो सुतलं किञ्जोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरम् अङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रवाणे दीवामहस्तव मुखम् च जनस्तव स्तो फालं चिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरभि अन्ये निबद्ध वपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्र पदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशा उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचनाचकटाक्षमोक्षः कर्णो दिशोऽश्वियुगलम् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्थरोष्ठो तारागणाश्च रदनाशमनश्च दंष्ट्रा मायाभिसहसितं श्वसितं समीरो जिह्वा जलं वचनमेष शकुन्दपङ्क्तिः सिद्धादय स्वरगणामुखरन्द्रमग्निः देवा भुजा स्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्मैह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये शेभप्रजापधिरसौ वृषणौ जित्रः श्रोणीस्थलं नृगगणाः हस्त्युष्ट्रसैन्धवमुगा गमनं तु कालः विप्रादिवर्णभवनं चारोचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यरिसमुदयस्तरवश्चरोमदीयादिदं वपुरनिर्वचनीयमेष ये दृज्जगन्मयवपुस्तव धर्मभाजां धर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवजे विमलात्मने ते वातालयाधिवनमोऽस्तु निरुन्धिरोगान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणा अखिलगुरो भगवन् नमस्ते